वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गणपती अथर्वशीर्ष ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पक्षिमाक्षभिर्यजत्राः स्थिरे अंगे तुष्टुवासः तनूभिर्व्यशं देवहितं यदायुः ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषः विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु ओम शांति शांति शांति। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवतो माम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमोशिषम् अवपश्चातात अवपुरस्तातात अवधरातात सर्वतों पाहि पाहि समन्तात त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमस्त्वं ब्रह्मामया त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वचयते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लेमेष्यति सर्वं जगदिदं त्वयि पश्यति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मा भूर्भुवस्सुरं गणादिं पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रुद्धम् एतत्त्वमनुसर्पं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शाक्तरूपं बिन्दुरुतरूपं नादः सन्धानं संहिता संधि सैषा गणेशविद्या गणकृषि निचृत गायत्री छन्दः गणपतिर्देवता ओम गणगणपते नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशं धारिणं रदं च हृदे हस्ते बिभ्राणं मूषकोध्वजं रक्तं लम्बोदर शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतः सृष्ट्या दो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यसो योगी योगिनावरः नमो रात्पते नमो गणपते नमः प्रमथपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्नाशिने शिवसुताय श्रीवर्तमूर्ते नमो नमः। एतदथर्वशीर्षयोधिते स ब्रह्मा भूया कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुज्यानो अपापो भवति सर्वत्राधियानो पविघ्नो भवति धर्मार्थ काम मोक्षं च विन्दति इदमथर्वशीर्षं शिष्याय न देयं यो यदि मोहाद्यासति स पापीया न भवति सहस्रावर्तनात् यं यं काममधीते तं तं तमनेन साधयते अनेन गणपतिं भीषंचति स वाग्मी भवति चतुर्था मनशरण जपति स विद्यावान् भवति इतत अथर्वं वाक्यं ब्रह्माद्या वर्णं विद्यात् न बिभेति कदाचनेति यो दुर्वा कुरेजति स वैश्रवणोपमो भवति यो लाजे यजति स यशोन्वा भवति स मेधान् वा भवति यो मोदक सहस्रेण यजति स वाञ्छित फलमवाप्नोति यः साज्जन्मभिर्यजति स सर्वलभते स सर्वलभते अष्टो ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्व भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति यः एवं वेद इत्युपनिषत् ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पक्षिमाक्षभिर्यजत्राः स्थिरे अंगे तुष्टुवासः तनूभिर्व्यशं देवहितं यदायुः ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषः
विश्ववेदाः स्वस्ति नस्तार्क्ष अरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु ॐ सहना भवतु सहनो भुनक्तु सह वीर्ये करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्ति।